अथ एकोनत्रिंशत् सर्गः। अथ तस्या प्रमेयस्य तद्वनं परिपृच्छतः विश्वामित्रो महातेजः व्याख्यातुमुपचक्रमे। इह राम महाबाहो विष्णुर्देववरः प्रभुः वर्षाणि सुबहून्येव तथा युगशतानि च तपश्चरणयोगार्थम् उवाससु महातपाः। एष पूर्वाश्रमो रामा वामनस्य महात्मनः सिद्धाश्रम इति ख्यातः सिद्धो ह्यत्र महातपः। एतस्मिन्नेव काले तु राजा वैरोच निर्बलिः निर्चित्य दैवतगणान् सेन्द्रांश्च समरुद्गणान् कारयामास तद्राज्यम् त्रिषु लोकेषु विश्रुतः। बलेस्तु यजमानस्य देवास्साग्निपुरोगमाः समागम्य स्वयं चैव विष्णुमोचुरिहाश्रमे। बलिर्वैरोच निर्विष्णो यजते यज्ञमुत्तमम् असमाप्ते क्रतौ तस्मिन् स्वकार्यमभिपद्यताम्। ये चैनमभिवर्तन्ते याचितारयितस्ततः यच्च यत्र यथावच्छ सर्वं तेभ्यः प्रयच्छति। सत्वं सुरहितार्थाय मायायोगमुपागतः वामनत्वं गतो विष्णो कुरु कल्याणमुत्तमम्। एतस्मिन्नन्तरे राम कश्यपोऽग्निसमप्रभः आदित्यासहितो राम दीप्यमान इव ओजसा। देवी सहायो भगवान् दिव्यं वर्षसहस्रकम् व्रतं समाप्य वरदम् तुष्टाव मधुसूदनम्। तपोमयं तपोराशिं तपोमो
मूर्तिं तपात्मकम् तपसा त्वां सुतप्तेन पश्यामि पुरुषोत्तमम् शरीरे तव पश्यामि जगत् सर्वमिदं प्रभो त्वं मनादिरनिर्देश्यः त्वामहं शरणं गतः तमुवाच हरिः प्रीतः कश्यपं धूतकल्मषम् वरं वरय भद्रन्ते वरार्होऽसि मतो मम तच्छ्रुत्वा वचनं तस्य मारीचः कश्यपो ब्रवीत् आदित्या देवतानां च मम चैवानुयाचतः वरं वरद सुप्रीतो दातुमर्हसि सुव्रत पुत्रत्वं गच्छ भगवन् आदित्या मम चानघा भ्राता भव यवीयांस्त्वं शक्रस्यासुरसूदन शोकार्तानां तु देवानां साहाय्यं कर्तुमर्हसि अयं सिद्धाश्रमो नाम प्रसादात्ते भविष्यति सिद्धे कर्मणि देवेश उत्तिष्ठ भगवन्नितः अथ विष्णुर्महातेजाः आदित्यां समजायत वामनं रूपमास्थाय वैरोचनिमुपागमत् त्रीन् क्रमानथ भिक्षित्वा प्रतिगृह्य च मानदः आक्रम्य लोकान् लोकात्मा सर्वभूतहिते रतः महेन्द्राय पुनः प्रादान् इयं य बलिमोजसा त्रैलोक्यं स महातेजाः चक्रे शक्रवशं पुनः तेनैष पूर्वमाक्रान्तः आश्रमश्रमनाशनः मयापि भक्त्या तस्यैष वामनस्योपभुज्यते एतमाश्रममायान्ति राक्षसा विघ्नकारिणः अत्रैव पुरुषव्याघ्र हन्तव्या दुष्टचारिणः अद्य गच्छामहे राम सिद्धाश्रममनुत्तमम्
तदाश्रमपदं तात तवाप्येतद्यथा मम प्रविशन्नाश्रमपदं व्यरोचत महामुनिः शशीवगतनीहारः पुनर्वसु समन्वितः तं दृष्ट्वा मुनयः सर्वे सिद्धाश्रमनिवासिनः उत्पत्योत्पत्य सहसा विश्वामित्रमपूजयन् यथार्हं चक्रिरे पूजां विश्वामित्राय धीमते तथैव राजपुत्राभ्याम् अकुर्वन्नतिथिक्रियाम् मुहूर्तमथ विश्रान्तौ राजपुत्रावरिन्दमौ प्राञ्जली मुनिशार्दूलम् ऊचतु रघुनन्दनौ अद्यैव दीक्षां प्रविश भद्रं ते मुनिपुङ्गव सिद्धाश्रमोऽयं सिद्ध स्यात् सत्यमस्तु वचस्तव एवमुक्तो महातेजः विश्वामित्रो महान् ऋषिः प्रविवेश तदा दीक्षां नियतो नियतेन्द्रियः कुमारावपि तां रात्रिम् उषित्वा सुसमाहितौ प्रभातकाले चोत्थाय पूर्वां संध्यामुपास्य च स्पृष्टोदकौ शुचीजप्यं समाप्य नियमेन च हुताग्निहोत्रमासीनम् विश्वामित्रमवन्दताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे एकोनत्रिंशः सर्गः